श्री श्री श्रीकृष्णपरमात्मा जाम्बवदीन्कुमारन् श्रीसाम्बन्नरुलिय श्रीसूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्तव प्रसण्डं कस्य पाद्मजं स्वेदपत्तमदं देवं दं सूर्यं प्रणमां लोहितं रदमारूढम् सर्वलोकपितामहं महापापहरं देवं दं सूर्यं प्रणमाम्यहं त्रैहुण्यञ्जमहासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं दं सूर्यं प्रणमाम्यहं ब्रह्मिदं तेजसां पुञ्जं वायुरागसमेव स प्रभुत्सवं सर्वलोकानां दं सूर्यं प्रणमाम्यहम् बन्धुघपुष्पसङ्कासं हारगुण्डलभूषितं एकचक्रधरं देवं दं सूर्यं प्रणमाम्यहं विश्वेश्वं विश्वकर्तारां महातेजप्रदीपनं महापापहरं देवं दं सूर्यं प्रणमां श्रीविष्णुं जगदां नादां ज्ञानविज्ञानमौषधं महापापहरं देवं दं सूर्यं प्रणमां यहं सूर्याष्टहं पडेन्नित्यं ग्रहपीडाप्रणासनम् अपुत्रो लपते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यहरोधिरवेर्दिनी सप्तजन्म भविद्रो हि जन्मजन्मतरित्रदः यस्त्रे यस्त्रेजेतुरवेर्दिनी नव्यादि सोगतारिद्र्यं सूर्यलोभं स गच्छति